श्रीकुलदेवी प्रातः स्मरण स्तोत्रम्। प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं, भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां। प्रातर्नमामि वरदां विश्वमातृं सनातनीं, मङ्गलां करुणामूर्तिं कुलरक्षापरायणां। प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं, यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम्। उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं। ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां। प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं, या शक्तिः सर्वभूतानां, या बुद्धिः सर्वदेहिनां, तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां। दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं। प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः, सा मे हृदि सदा देवे वसतु कुलनायिका। प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा, गृहाण कुलदेवे त्वं नमस्ते करुणामये। प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं, भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां। प्रातर्नमामि वरदां विश्वमातृं सनातनीं, मङ्गलां करुणामूर्तिं कुलरक्षापरायणां। प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं, यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम्। उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं। ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां। प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं, या शक्तिः सर्वभूतानां, या बुद्धिः सर्वदेहिनां, तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां। दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं। प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः, सा मे हृदि सदा देवे वसतु कुलनायिका। प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा, गृहाण कुलदेवे त्वं नमस्ते करुणामये। प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं, भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां। प्रातर्नमामि वरदां विश्वमातृं सनातनीं, मङ्गलां करुणामूर्तिं कुलरक्षापरायणां। प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं, यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम्। उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां
स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवे वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां प्रातर्नमामि वरदां विश्वमातृं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम् उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवे वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां प्रातर्नमामि वरदां विश्वमातृं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम् उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं
शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवी वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां प्रातर्नमामि वरदां विश्वमात्रीं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम् उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवी वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां प्रातर्नमामि वरदां विश्वमात्रीं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम् उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवी वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां प्रातर्नमामि वरदां विश्वमात्रीं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां प्रातर्भजामि तां देवीं
सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम् उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवे वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां प्रातर्नमामि वरदां विश्वमातृं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम् उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवे वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां प्रातर्नमामि वरदां विश्वमातृं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम् उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां
दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवे वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां प्रातर्नमामि वरदां विश्वमातृं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम् उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवे वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां प्रातर्नमामि वरदां विश्वमातृं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम् उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवे वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां
प्रातर्नमामि वरदां विश्वमात्रीं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम् उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवे वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां प्रातर्नमामि वरदां विश्वमात्रीं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम् उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवे वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां प्रातर्नमामि वरदां विश्वमात्रीं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम् उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं
या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवे वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां प्रातर्नमामि वरदां विश्वमातृं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम् उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवे वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां प्रातर्नमामि वरदां विश्वमातृं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम् उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवे वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं
नमस्ते करुणामये। प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां। प्रातर्नमामि वरदां विश्वमात्रीं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां। प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम्। उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां। प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां। दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं। प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवी वसतु कुलनायिका। प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये। प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां। प्रातर्नमामि वरदां विश्वमात्रीं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां। प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम्। उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां। प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां। दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं। प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवी वसतु कुलनायिका। प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये। प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां। प्रातर्नमामि वरदां विश्वमात्रीं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां। प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम्। उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं
भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवे वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां प्रातर्नमामि वरदां विश्वमातृं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम् उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः सा मे हृदि सदा देवे वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवे त्वं नमस्ते करुणामये प्रातः स्मरामि तां देवीं कुलदीपप्रकाशिनीं भक्तानुग्रहकर्त्रीं तां नमामि कुलदेवतां प्रातर्नमामि वरदां विश्वमातृं सनातनीं मङ्गलां करुणामूर्तिं कुलरक्षापरायणां प्रातर्भजामि तां देवीं सर्वशक्तिस्वरूपिणीं यस्याः कृपाकटाक्षेण सिद्धिर्भवति देहिनाम् उदयादित्यसङ्काशां रक्तपद्मनिभेक्षणां स्मरामि कुलमातारं भक्तहृत्पद्मवासिनीं ब्रह्मविष्णुशिवैर्वन्द्यां योगिसिद्धनिषेवितां प्रातःकाले नमस्यामि कुलदेवीं दयानिधिं या शक्तिः सर्वभूतानां या बुद्धिः सर्वदेहिनां तां नमामि जगद्धात्रीं कुलदेवीं शुभप्रदां दुर्गां लक्ष्मीं तथा गौरीं मातृरूपेण संस्थितां स्मरामि भक्तिभावेन कुलदेवीं सनातनीं प्रभाते या स्मृता नित्यं शुद्धचित्तैर्महात्मभिः
सा मे हृदि सदा देवी वसतु कुलनायिका प्रातः स्मरणमेतत्ते भक्त्या युक्तेन चेतसा गृहाण कुलदेवी त्वं नमस्ते करुणामये श्रीकुलदेवी प्रातः स्मरणस्तोत्रम् कुलदेव्यार्पणमस्तु।